ॐ नमो भगवते रुद्राय। अथ श्रीमाहेश्वरकवचम्। राजोवाच अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभागा विस्तरेण ममाग्रतः। भृगुरुवाच कवचं महेश्वरं राजन् देवैरपि सुदुर्लभम् यः करोति स्वगात्रेषु पूतात्मा सम्भवेन्नरः। कृत्वा न्यासमिमं यस्तो सङ्ग्राम प्रविशेन्नरः न शरास्तोमरास्तस्य खड्गशक्तिपरश्वधाः प्रभवन्ति रिपुः क्वापि भवेच्छिव पराक्रमः। व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादश कुशः साग्रैर्मुक्तो भवति नान्यथा। न भूता न पिशाचाश्च कूष्माण्डा न विनायकाः शिवस्मरणमात्रेण न विशन्ति कलेवरे। त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धना। ॐ स्वच्छन्दभैरवः प्राच्या माग्नेय्यां शिखिलोचनः भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः। वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः। दिग्वासाः सौम्यतो नित्यम् ऐशान्यां मदनान्तकः। वामदेव ऊर्ध्वतो रक्षेत् धूरक्षेत्रत्रिलोचनः। पुरारिः पुरतः पातु कपर्दी पातु पृष्ठतः। विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा। माहेश्वरः शिरोभागे भवो भाले सदावतु। भ्रुवोर्मध्ये महातेजास्त्रिनेत्रो नेत्रयोर्द्वयोः। पिनाके नासिकादेशे कर्णयोर्गिरिजापतिः। उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः। जिह्वायामन्धकध्वंसे दन्तान् रक्षतु मृत्युजेत्। नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः। त्रिपुरारिः स्कन्धदेशे बाह्वोश्च चन्द्रशेखरः। हस्तिचर्मधरो हस्ते नखाङ्गुलिषु शूलभ्रेत्। भवानीशः पातु हृदयं पातु उदरकटिर्मृडः। गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः। जङ्घोरुचरणे भीमः सर्वाङ्गे केशवप्रियः। रोमकोपे विरूपाक्षः शब्दे स्पर्शे च यो गवेत्। रक्तमज्जावसामास शुक्रे वसुगणार्चितः। प्राणापानसमानेषु दानव्यानेषु धूर्जटेः। रक्षाहीनं तु यस्थानं वर्जितं कवचेन यत् तत्सर्वं रक्ष मे देव व्याधिदुर्गज्वरादितः। कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखम्। ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं कुशः सम्मार्ज्य सम्मार्ज्य शिपे द्वीपशिखे ज्वरम्। एकाहिकं द्वयाहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम्। अन्यदुःखदुराधर्षं कर्म चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमकामसम्भवं। भूताभिषङ्गसगर्तं भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर। जहि देहं मनुष्यस्य दीपं गच्छ महाज्वर। कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं न बाधन्ते व्याधयस्तं
बालग्रहभयाश्च ये लोताविस्फोटकं घोरा शिरोर्तिच्छर्दिविग्रहं कामलाक्षयकासञ्च गुल्माश्मरिभगन्धरान् शूलोन्मादञ्च हृद्रोगं यक्रतं पाण्डुविद्रधिम् अतिसारादयो रोगा डाकिनी ग्रहपीडितां पामाविचर्चिकाद्रो कुष्ठव्याधिविशार्दनं स्मरणान्नाशयत्याशो कवचं शूलपाणिनः यस्तु स्मरति नित्यं वै यस्तु धारयते नरः समुक्तः सर्वपापेभ्यो वसेच्छिवपुरे चिरम् सख्यव्रतस्य दानस्य यज्ञस्यास्तेव शास्त्रतः न संख्या विद्यते शम्भोः सर्वकामफलप्रदम् श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनुत्तमं न तत्र कलहोद्वेगं नाकालमरणं भवेत् नाल्पप्रजाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावुकप्रदं माहेश्वरस्य कवचं सर्वव्याधिनिशोधनं यः पठेच्चेन्नरो नित्यं सव्रजेच्छाङ्करं पुरम् राजोवाच अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभागा विस्तरेण ममाग्रतः भृगुरुवाच कवचं महेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पूतात्मा सम्भवेन्नरः कृत्वा न्यासमिमं यस्तो सङ्ग्रामप्रविशेन्नरः न शरास्तोमरास्तस्य खड्गशक्तिपरश्वधाः प्रभवन्ति रिपुः क्वापि भवेच्छिवपराक्रमः व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादशकुशः साग्रैर्मुक्तो भवति नान्यथा न भूतान पिशाचाश्च कूष्माण्डान विनायकाः शिवस्मरणमात्रेण न विशन्ति कलेवरे त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धना ॐ स्वच्छन्दभैरवः प्राच्या माग्नेय्यां शिखिलोचनः भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः दिग्वासाः सौम्यतो नित्यम् ऐशान्यां मदनान्तकः वामदेव ऊर्ध्वतो रक्षेत् धूरक्षेत्रत्रिलोचनः पुरारिः पुरतः पातु कपर्दी पातु पृष्ठतः विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा माहेश्वरः शिरोभागे भवो भाले सदावतु भ्रुवोर्मध्ये महातेजास्त्रिनेत्रो नेत्रयोर्द्वयोः पिनाके नासिकादेशे कर्णयोर्गिरिजापतिः उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः जिह्वायां मन्धकध्वंसे दन्तान् रक्षतु मृत्युजेत् नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः त्रिपुरारिः स्कन्धदेशे बाह्वोश्च चन्द्रशेखरः हस्तिचर्मधरो हस्ते नखाङ्गुलिषु शूलभृत् भवानीशः पातु हृदयं पातु उदरकटिर्मृडः गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः जङ्घोरुचरणे भीमः सर्वाङ्गे केशवप्रियः रोमकोपे विरूपाक्षः
शब्दे स्पर्शे च योगवेत् रक्तमज्जावसामास शुक्रे वसुगणार्चितः प्राणापानसमानेषु दानव्यानेषु धूर्जटेः रक्षाहीनं तु यस्थानं वर्जितं कवचेन यत् तत्सर्वं रक्ष मे देव व्याधिदुर्गज्वरादितः कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखं ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं कुशैः सम्मार्ज्य शिपे द्वीपशिखे ज्वरम् एकाहिकं द्वयाहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम् अन्यदुःखदुराधर्षं कर्म चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमकामसम्भवं भूताभिषङ्गसगर्तं भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर जहि देहं मनुष्यस्य दीपं गच्छ महाज्वर कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये लोताविस्फोटकं घोरा शिरोर्तिच्छर्दिविग्रहं कामलाक्षयकासञ्च गुल्माश्मरिभगन्धरान् शूलोन्मादञ्च हृद्रोगं यक्रतं पाण्डुविद्रधिम् अतिसारादयो रोगा डाकिनीग्रहपीडितां पामाविचर्चिकाद्रो कुष्ठव्याधिविशार्दनं स्मरणान्नाशयत्याशो कवचं शूलपाणिनः यस्तु स्मरति नित्यं वै यस्तु धारयते नरः स मुक्तः सर्वपापेभ्यो वसेच्छिवपुरे चिरम् सख्यव्रतस्य दानस्य यज्ञस्यास्तेव शास्त्रतः न संख्या विद्यते शम्भोः सर्वकामफलप्रदं श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनुत्तमं न तत्र कलहोद्वेगं नाकालमरणं भवेत् नाल्पप्रजाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावुकप्रदं माहेश्वरस्य कवचं सर्वव्याधिनिशोधनं यः पठेच्चेन्नरो नित्यं स व्रजेच्छाङ्करं पुरम् राजोवाच अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभाग विस्तरेण ममाग्रतः भृगुरुवाच कवचं महेश्वरं राजन् देवैरपि सुदुर्लभम् यः करोति स्वगात्रेषु पूतात्मा सम्भवेन्नरः कृत्वा न्यासमिमं यस्तो सङ्ग्राम प्रविशेन्नरः न शरास्तोमरास्तस्य खड्गशक्तिपरश्वधाः प्रभवन्ति रिपुः क्वापि भवेच्छिवपराक्रमः व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादशकुशः साग्रैर्मुक्तो भवति नान्यथा न भूता न पिशाचाश्च कूष्माण्डा न विनायकाः शिवस्मरणमात्रेण न विशन्ति कलेवरे त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धना ॐ स्वच्छन्दभैरवः प्राच्या माग्नेय्यां शिखिलोचनः भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः वारुणे वृषकेतुश्च
वायौ रक्षतु शङ्करः दिग्वासाः सौम्यतो नित्यम् ऐशान्यां मदनान्तकः वामदेव ऊर्ध्वतो रक्षेत् धूरक्षेत्रत्रिलोचनः पुरारिः पुरतः पातु कपर्दी पातु पृष्ठतः विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा माहेश्वरः शिरोभागे भवो भाले सदावतु भ्रुवोर्मध्ये महातेजास्त्रिनेत्रो नेत्रयोर्द्वयोः पिनाके नासिकादेशे कर्णयोर्गिरिजापतिः उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः जिह्वायामन्धकध्वंसे दन्तान् रक्षतु मृत्युजेत् नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः त्रिपुरारिः स्कन्धदेशे बाह्वोश्च चन्द्रशेखरः हस्तिचर्मधरो हस्ते नखाङ्गुलिशुशूलभृत् भवानीशः पातु हृदयं पातु उदरकटिर्मृडः गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः जङ्घोरुचरणे भीमः सर्वाङ्गे केशवप्रियः रोमकोपे विरूपाक्षः शब्दे स्पर्शे च यो गवेत् रक्तमज्जावसामास शुक्रे वसुगणार्चितः प्राणापानसमानेषु दानव्यानेषु धूर्जटेः रक्षाहीनं तु यस्थानं वर्जितं कवचेन यत् तत्सर्वं रक्ष मे देव व्याधिदुर्गज्वरादितः कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखं ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं कुशः सम्मार्ज्य सम्मार्ज्य शिपे द्वीपशिखे ज्वरम् एकाहिकं द्वयाहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम् अन्यदुःखदुराधर्षं कर्म चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमकामसम्भवं भूताभिषङ्गसगर्तं भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर जहि देहं मनुष्यस्य दीपं गच्छ महाज्वर कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये लोताविस्फोटकं घोरा शिरोर्तिच्छर्दिविग्रहं कामलाक्षयकासञ्च गुल्माश्मरिभगन्धरान् शूलोन्मादञ्च हृद्रोगं यक्रतं पाण्डुविद्रधिम् अतिसारादयो रोगा डाकिनीग्रहपीडितां पामाविचर्चिकाद्रो कुष्ठव्याधिविशार्दनं स्मरणान्नाशयत्याशो कवचं शूलपाणिनः यस्तु स्मरति नित्यं वै यस्तु धारयते नरः समुक्तः सर्वपापेभ्यो वसेच्छिवपुरे चिरम् सख्यव्रतस्य दानस्य यज्ञस्यास्तेव शास्त्रतः न संख्या विद्यते शम्भोः सर्वकामफलप्रदम् श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनुत्तमं न तत्र कलहोद्वेगं नाकालमरणं भवेत् नाल्पप्रजाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावुकप्रदं माहेश्वरस्य कवचं सर्वव्याधिनिशोधनं यः पठेच्चेन्नरो नित्यं सव्रजेच्छाङ्करं पुरम्
राजोवाच अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभागा विस्तरेण ममाग्रतः। भृगुरुवाच कवचं महेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पूतात्मा सम्भवेन्नरः। कृत्वा न्यासमिमं यस्तो सङ्ग्राम प्रविशेन्नरः न शरास्तोमरास्तस्य खड्गशक्तिपरश्वधाः प्रभवन्ति रिपुः क्वापि भवेच्छिव पराक्रमः। व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादशकुशः साग्रैर्मुक्तो भवति नान्यथा न भूतान पिशाचाश्च कूष्माण्डान विनायकाः शिवस्मरणमात्रेण न विशन्ति कलेवरे। त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धना। ॐ स्वच्छन्दभैरवः प्राच्या माग्नेय्यां शिखिलोचनः भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः दिग्वासाः सौम्यतो नित्यम् ऐशान्यां मदनान्तकः वामदेव ऊर्ध्वतो रक्षेत् धूरक्षेत्रत्रिलोचनः पुरारिः पुरतः पातु कपर्दी पातु पृष्ठतः विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा माहेश्वरः शिरोभागे भवो भाले सदावतु भ्रुवोर्मध्ये महातेजास्त्रिनेत्रो नेत्रयोर्द्वयोः पिनाके नासिकादेशे कर्णयोर्गिरिजापतिः उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः जिह्वायां मन्धकध्वंसे दन्तान् रक्षतु मृत्युजेत् नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः त्रिपुरारिः स्कन्धदेशे बाह्वोश्च चन्द्रशेखरः हस्तिचर्मधरो हस्ते नखाङ्गुलिषु शूलभृत् भवानीशः पातु हृदयं पातु उदरकटिर्मृडः गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः जङ्घोरुचरणे भीमः सर्वाङ्गे केशवप्रियः रोमकोपे विरूपाक्षः शब्दे स्पर्शे च योगवेत् रक्तमज्जावसामासा शुक्रेव सुगणार्चितः प्राणापानसमानेषु दानव्यानेषु धूर्जटेः रक्षाहीनं तु यस्थानं वर्जितं कवचेन यत् तत्सर्वं रक्ष मे देव व्याधिदुर्गज्वरादितः कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखं ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं कुशैः सम्मार्ज्य शिपे द्वीपशिखे ज्वरम् एकाहिकं द्वयाहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम् अन्यदुःखदुराधर्षं कर्म चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमकामसम्भवं भूताभिषङ्गसगर्तं भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर जहि देहं मनुष्यस्य दीपं गच्छ महाज्वर कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये लूताविस्फोटकं घोरा शिरोर्तिच्छर्दिविग्रहं
कामलाक्षयकासञ्च गुल्माश्मरिभगन्धरान् शूलोन्मादञ्च हृद्रोगं यक्रतं पाण्डुविद्रधिम् अतिसारादयो रोगा डाकिनीग्रहपीडितां पामाविचर्चिकाद्रो कुष्ठव्याधिविशार्दनम् स्मरणान्नाशयत्याशो कवचं शूलपाणिनः यस्तु स्मरति नित्यं वै यस्तु धारयते नरः स मुक्तः सर्वपापेभ्यो वसेच्छिवपुरे चिरम् सख्यव्रतस्य दानस्य यज्ञस्यास्तेव शास्त्रतः न संख्या विद्यते शम्भोः सर्वकामफलप्रदम् श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकम् लिखितं तिष्ठते यस्य गृहे सम्यगनुत्तमम् न तत्र कलहोद्वेगं नाकालमरणं भवेत् नाल्पप्रजाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावुकप्रदं माहेश्वरस्य कवचं सर्वव्याधिनिशोधनं यः पठेच्चेन्नरो नित्यं स व्रजेच्छाङ्करं पुरम् राजोवाच अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभाग विस्तरेण ममाग्रतः भृगुरुवाच कवचं महेश्वरं राजन् देवैरपि सुदुर्लभम् यः करोति स्वगात्रेषु पूतात्मा सम्भवेन्नरः कृत्वा न्यासमिमं यस्तो सङ्ग्राम प्रविशेन्नरः न शरास्तोमरास्तस्य खड्गशक्तिपरश्वधाः प्रभवन्ति रिपुः क्वापि भवेच्छिव पराक्रमः व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादशकुशः साग्रैर्मुक्तो भवति नान्यथा न भूता न पिशाचाश्च कूष्माण्डा न विनायकाः शिवस्मरणमात्रेण न विशन्ति कलेवरे त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धना ॐ स्वच्छन्दभैरवः प्राच्या माग्नेय्यां शिखिलोचनः भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः दिग्वासाः सौम्यतो नित्यम् ऐशान्यां मदनान्तकः वामदेव ऊर्ध्वतो रक्षेत् धूरक्षेत्रत्रिलोचनः पुरारिः पुरतः पातु कपर्दी पातु पृष्ठतः विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा माहेश्वरः शिरोभागे भवो भाले सदावतु भ्रुवोर्मध्ये महातेजास्त्रिनेत्रो नेत्रयोर्द्वयोः पिनाके नासिकादेशे कर्णयोर्गिरिजापतिः उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः जिह्वायामन्धकध्वंसे दन्तान् रक्षतु मृत्युजेत् नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः त्रिपुरारिः स्कन्धदेशे बाह्वोश्च चन्द्रशेखरः हस्तिचर्मधरो हस्ते नखाङ्गुलिशुशूलभृत् भवानीशः पातु हृदयं पातु ऊदरकटिर्मृडः गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः जङ्घोरुचरणे भीमः सर्वाङ्गे केशवप्रियः रोमकोपे विरूपाक्षः शब्दे स्पर्शे च यो गवेत् रक्तमज्जावसामास शुक्रे वसुगणार्चितः
प्राणापानसमानेषु दानव्यानेषु धूर्जटेः रक्षाहीनं तु यस्थानं वर्जितं कवचेन यत् तत्सर्वं रक्ष मे देव व्याधिदुर्गज्वरादितः। कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखम्। ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं कुशः सम्मार्ज्य सम्मार्ज्य क्षिपे द्वीपशिखे ज्वरम्। एकाहिकं द्वयाहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम्। अन्यदुःखदुराधर्षं कर्म चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमकामसम्भवं भूताभिषङ्गसगर्तं भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर। जहि देहं मनुष्यस्य दीपं गच्छ महाज्वर कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं। न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये लोताविस्फोटकं घोरा शिरोर्तिच्छर्दिविग्रहं कामलाक्षयकासञ्च गुल्माश्मरिभगन्धरान् शूलोन्मादञ्च हृद्रोगं यक्रतं पाण्डुविद्रधिम्। अतिसारादयो रोगा डाकिनीग्रहपीडितां पामाविचर्चिकाद्रो कुष्ठव्याधिविशार्दनं स्मरणान्नाशयत्याशो कवचं शूलपाणिनः। यस्तु स्मरति नित्यं वै यस्तु धारयते नरः स मुक्तः सर्वपापेभ्यो वसेच्छिवपुरे चिरम्। सख्यव्रतस्य दानस्य यज्ञस्यास्तेव शास्त्रतः न संख्या विद्यते शम्भोः सर्वकामफलप्रदम्। श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनुत्तमम्। न तत्र कलहोद्वेगं नाकालमरणं भवेत् नाल्पप्रजाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः। तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावुकप्रदम्। माहेश्वरस्य कवचं सर्वव्याधिनिशोधनं यः पठेच्चेन्नरो नित्यं स व्रजेच्छाङ्करं पुरम्। राजोवाच अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभागा विस्तरेण ममाग्रतः। भृगुरुवाच कवचं महेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पूतात्मा सम्भवेन्नरः। कृत्वा न्यासमिमं यस्तो सङ्ग्रामप्रविशेन्नरः न शरास्तोमरास्तस्य खड्गशक्तिपरश्वधाः प्रभवन्ति रिपुः क्वापि भवेच्छिवपराक्रमः। व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादशकुशः साग्रैर्मुक्तो भवति नान्यथा। न भूतान पिशाचाश्च कूष्माण्डान विनायकाः शिवस्मरणमात्रेण न विशन्ति कलेवरे। त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धना। ॐ स्वच्छन्दभैरवः प्राच्या माग्नेय्यां शिखिलोचनः भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः। वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः। दिग्वासाः सौम्यतो नित्यं
ऐशान्यां मदनान्तकः वामदेव ऊर्ध्वतो रक्षेत् धूरक्षेत्रत्रिलोचनः पुरारिः पुरतः पातु कपर्दी पातु पृष्ठतः विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा माहेश्वरः शिरोभागे भवो भाले सदावतु भ्रुवोर्मध्ये महातेजास्त्रिनेत्रो नेत्रयोर्द्वयोः पिनाके नासिकादेशे कर्णयोर्गिरिजापतिः उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः जिह्वायामन्धकध्वंसे दन्तान् रक्षतु मृत्युजेत् नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः त्रिपुरारिः स्कन्धदेशे बाह्वोश्च चन्द्रशेखरः हस्तिचर्मधरो हस्ते नखाङ्गुलिषु शूलभ्रेत् भवानीशः पातु हृदयं पातु उदरकटिर्मृडः गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः जङ्घोरुचरणे भीमः सर्वाङ्गे केशवप्रियः रोमकोपे विरूपाक्षः शब्दे स्पर्शे च योगवेत् रक्तमज्जावसामासा शुक्रे वसुगणार्चितः प्राणापानसमानेषु दानव्यानेषु धूर्जटेः रक्षाहीनं तु यस्थानं वर्जितं कवचेन यत् तत्सर्वं रक्ष मे देव व्याधिदुर्गज्वरादितः कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखं ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं कुशैः सम्मार्ज्य शिपे द्वीपशिखे ज्वरम् एकाहिकं द्वयाहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम् अन्यदुःखदुराधर्षं कर्म चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमकामसम्भवं भूताभिषङ्गसगर्तं भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर जहि देहं मनुष्यस्य दीपं गच्छ महाज्वर कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये लोताविस्फोटकं घोरा शिरोर्तिच्छर्दिविग्रहं कामलाक्षयकासञ्च गुल्माश्मरिभगन्धरान् शूलोन्मादञ्च हृद्रोगं यक्रतं पाण्डुविद्रधिम् अतिसारादयो रोगा डाकिनीग्रहपीडितां पामाविचर्चिकाद्रो कुष्ठव्याधिविशार्दनं स्मरणान्नाशयत्याशो कवचं शूलपाणिनः यस्तु स्मरति नित्यं वै यस्तु धारयते नरः समुक्तः सर्वपापेभ्यो वसेच्छिवपुरे चिरम् सख्यव्रतस्य दानस्य यज्ञस्यास्तेव शास्त्रतः न संख्या विद्यते शम्भोः सर्वकामफलप्रदम् श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनुत्तमं न तत्र कलहोद्वेगं नाकालमरणं भवेत् नाल्पप्रजाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावुकप्रदं माहेश्वरस्य कवचं सर्वव्याधिनिशोधनं यः पठेच्चेन्नरो नित्यं सव्रजेच्छाङ्करं पुरं राजोवाच अङ्गन्यासं यदुक्तं भो
महेशाक्षरसंयुतं विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभाग विस्तरेण ममाग्रतः। भृगुरुवाच कवचं महेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पूतात्मा सम्भवेन्नरः। कृत्वा न्यासमिमं यस्तो सङ्ग्राम प्रविशेन्नरः न शरास्तोमरास्तस्य खड्गशक्तिपरश्वधाः प्रभवन्ति रिपुः क्वापि भवेच्छिव पराक्रमः। व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादश कुशः साग्रैर्मुक्तो भवति नान्यथा न भूता न पिशाचाश्च कूष्माण्डा न विनायकाः शिवस्मरणमात्रेण न विशन्ति कलेवरे। त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धना। ॐ स्वच्छन्दभैरवः प्राच्या माग्नेय्यां शिखिलोचनः भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः। वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः। दिग्वासाः सौम्यतो नित्यम् ऐशान्यां मदनान्तकः। वामदेव ऊर्ध्वतो रक्षेत् धूरक्षेत्रत्रिलोचनः। पुरारिः पुरतः पातु कपर्दी पातु पृष्ठतः। विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा। माहेश्वरः शिरोभागे भवो भाले सदावतु। भ्रुवोर्मध्ये महातेजास्त्रिनेत्रो नेत्रयोर्द्वयोः। पिनाके नासिकादेशे कर्णयोर्गिरिजापतिः। उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः। जिह्वायां मन्धकध्वंसे दन्तान् रक्षतु मृत्युजेत्। नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः। त्रिपुरारिः स्कन्धदेशे बाह्वोश्च चन्द्रशेखरः। हस्तिचर्मधरो हस्ते नखाङ्गुलिषु शूलभ्रेत्। भवानीशः पातु हृदयं पातु ऊदरकटिर्मृडः। गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः। जङ्घोरुचरणे भीमः सर्वाङ्गे केशवप्रियः। रोमकोपे विरूपाक्षः शब्दे स्पर्शे च योगवेत्। रक्तमज्जावसामास शुक्रे वसुगणार्चितः। प्राणापानसमानेषु दानव्यानेषु धूर्जटेः। रक्षाहीनं तु यस्थानं वर्जितं कवचेन यत् तत्सर्वं रक्ष मे देव व्याधिदुर्गज्वरादितः। कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा। निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखम्। ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं। कुशैः सम्मार्ज्य सम्मार्ज्य शिपे द्वीपशिखे ज्वरम्। एकाहिकं द्वयाहिकं वा तृतीयकचतुर्थकं। वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम्। अन्यदुःखदुराधर्षं कर्म चाभिचारिकं। धातुस्थं कफसम्मिश्रं विषमकामसम्भवम्। भूताभिषङ्गसगर्तं भूतचेष्टादिसंस्थितं। शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर। जहि देहं मनुष्यस्य दीपं गच्छ महाज्वर। कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं। न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये। लोताविस्फोटकं घोरा शिरोर्तिच्छर्दिविग्रहं। कामलाक्षयकासञ्च गुल्माश्मरिभगन्धरान्
शूलोन्मादं च हृद्रोगं यकृतं पाण्डुविद्रधिम् अतिसारादयो रोगा डाकिनीग्रहपीडितां पामाविचर्चिकाद्रो कुष्ठव्याधिविशार्दनं स्मरणान्नाशयत्याशो कवचं शूलपाणिनः यस्तु स्मरति नित्यं वै यस्तु धारयते नरः स मुक्तः सर्वपापेभ्यो वसेच्छिवपुरे चिरम् सख्यव्रतस्य दानस्य यज्ञस्यास्तेव शास्त्रतः न संख्या विद्यते शम्भोः सर्वकामफलप्रदम् श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनुत्तमं न तत्र कलहोद्वेगं नाकालमरणं भवेत् नाल्पप्रजाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावुकप्रदं माहेश्वरस्य कवचं सर्वव्याधिनिशोधनं यः पठेच्चेन्नरो नित्यं स व्रजेच्छाङ्करं पुरम् राजोवाच अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभागा विस्तरेण ममाग्रतः भृगुरुवाच कवचं महेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पूतात्मा सम्भवेन्नरः कृत्वा न्यासमिमं यस्तो सङ्ग्रामप्रविशेन्नरः न शरास्तोमरास्तस्य खड्गशक्तिपरश्वधाः प्रभवन्ति रिपुः क्वापि भवेच्छिवपराक्रमः व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादशकुशः साग्रैर्मुक्तो भवति नान्यथा न भूतान पिशाचाश्च कूष्माण्डान विनायकाः शिवस्मरणमात्रेण न विशन्ति कलेवरे त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धना ॐ स्वच्छन्दभैरवः प्राच्या माग्नेय्यां शिखिलोचनः भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः दिग्वासाः सौम्यतो नित्यम् ऐशान्यां मदनान्तकः वामदेव ऊर्ध्वतो रक्षेत् धूरक्षेत्रत्रिलोचनः पुरारिः पुरतः पातु कपर्दी पातु पृष्ठतः विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा माहेश्वरः शिरोभागे भवो भाले सदावतु भ्रुवोर्मध्ये महातेजास्त्रिनेत्रो नेत्रयोर्द्वयोः पिनाके नासिकादेशे कर्णयोर्गिरिजापतिः उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः जिह्वायामन्धकध्वंसे दन्तान् रक्षतु मृत्युजेत् नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः त्रिपुरारिः स्कन्धदेशे बाह्वोश्च चन्द्रशेखरः हस्तिचर्मधरो हस्ते नखाङ्गुलिषु शूलभृत् भवानीशः पातु हृदयं पातु उदरकटिर्मृडः गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः जङ्घोरुचरणे भीमः सर्वाङ्गे केशवप्रियः रोमकोपे विरूपाक्षः शब्दे स्पर्शे च योगवेत् रक्तमज्जावसामास शुक्रे वसुगणार्चितः प्राणापानसमानेषु दानव्यानेषु धूर्जटेः
रक्षाहीनं तु यस्थानं वर्जितं कवचेन यत् तत्सर्वं रक्ष मे देव व्याधिदुर्गज्वरादितः। कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखं। ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं कुशैः सम्मार्ज्य सम्मार्ज्य क्षिपे द्वीपशिखे ज्वरम्। एकाहिकं द्वयाहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम्। अन्यदुःखदुराधर्षं कर्म चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमकामसम्भवम्। भूताभिषङ्गसगर्तं भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर। जहि देहं मनुष्यस्य दीपं गच्छ महाज्वर कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं। न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये लूताविस्फोटकं घोरा शिरोर्तिच्छर्दिविग्रहं कामलाक्षयकासञ्च गुल्माश्मरिभगन्धरान् शूलोन्मादञ्च हृद्रोगं यक्रतं पाण्डुविद्रधिम्। अतिसारादयो रोगा डाकिनीग्रहपीडितां पामाविचर्चिकाद्रो कुष्ठव्याधिविशार्दनं स्मरणान्नाशयत्याशो कवचं शूलपाणिनः। यस्तु स्मरति नित्यं वै यस्तु धारयते नरः स मुक्तः सर्वपापेभ्यो वसेच्छिवपुरे चिरम्। सख्यव्रतस्य दानस्य यज्ञस्यास्तेव शास्त्रतः न संख्या विद्यते शम्भोः सर्वकामफलप्रदम्। श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनुत्तमं। न तत्र कलहोद्वेगं नाकालमरणं भवेत् नाल्पप्रजाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः। तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावुकप्रदं। माहेश्वरस्य कवचं सर्वव्याधिनिशोधनं यः पठेच्चेन्नरो नित्यं स व्रजेच्छाङ्करं पुरम्। राजोवाच अङ्गन्यासं यदुक्तं भो महेशाक्षरसंयुतं विधानं कीदृशं तस्य कर्तव्यं केन हेतुना तद्वदस्व महाभाग विस्तरेण ममाग्रतः। भृगुरुवाच कवचं महेश्वरं राजन् देवैरपि सुदुर्लभं यः करोति स्वगात्रेषु पूतात्मा सम्भवेन्नरः। कृत्वा न्यासमिमं यस्तो सङ्ग्रामप्रविशेन्नरः न शरास्तोमरास्तस्य खड्गशक्तिपरश्वधाः प्रभवन्ति रिपुः क्वापि भवेच्छिवपराक्रमः। व्याधिग्रस्तस्तु यः कश्चित् कारयेच्चैव मार्जनम् एकादशकुशः साग्रैर्मुक्तो भवति नान्यथा। न भूता न पिशाचाश्च कूष्माण्डा न विनायकाः शिवस्मरणमात्रेण न विशन्ति कलेवरे। त्राहि मां देव दुष्प्रेक्ष्य शत्रूणां भयवर्धना। ॐ स्वच्छन्दभैरवः प्राच्या माग्नेय्यां शिखिलोचनः भूतेशो दक्षिणे भागे नैऋत्यां भीमदर्शनः। वारुणे वृषकेतुश्च वायौ रक्षतु शङ्करः। दिग्वासाः सौम्यतो नित्यम् ऐशान्यां मदनान्तकः। वामदेव ऊर्ध्वतो रक्षेत्
धूरक्षेत्रत्रिलोचनः पुरारिः पुरतः पातु कपर्दी पातु पृष्ठतः विश्वेशो दक्षिणे भागे वामे कालीपतिः सदा माहेश्वरः शिरोभागे भवो भाले सदावतु भ्रुवोर्मध्ये महातेजास्त्रिनेत्रो नेत्रयोर्द्वयोः पिनाके नासिकादेशे कर्णयोर्गिरिजापतिः उग्रः कपोलतो रक्षेन् मुखदेशे महाभुजः जिह्वायां मन्धकध्वंसे दन्तान् रक्षतु मृत्युजेत् नीलकण्ठः सदा कण्ठे पृष्ठे कामाङ्गनाशनः त्रिपुरारिः स्कन्धदेशे बाह्वोश्च चन्द्रशेखरः हस्तिचर्मधरो हस्ते नखाङ्गुलिशुशूलभृत् भवानीशः पातु हृदयं पातु उदरकटिर्मृडः गुदे लिङ्गे च मेढ्रे च नाभौ च प्रमथाधिपः जङ्घोरुचरणे भीमः सर्वाङ्गे केशवप्रियः रोमकोपे विरूपाक्षः शब्दे स्पर्शे च योगवेत् रक्तमज्जावसामासा शुक्रेव सुगणार्चितः प्राणापानसमानेषु दानव्यानेषु धूर्जटेः रक्षाहीनं तु यस्थानं वर्जितं कवचेन यत् तत्सर्वं रक्ष मे देव व्याधिदुर्गज्वरादितः कार्यं कर्म त्विदं प्राज्ञैर्दीपं प्रज्वाल्य सर्पिषा निवेद्य शिखिनेत्राय वारयेच्चोत्तरं मुखं ज्वरदाह परिक्रान्तं तथान्यव्याधिसंयुतं कुशः सम्मार्ज्य सम्मार्ज्य शिपे द्वीपशिखे ज्वरम् एकाहिकं द्वयाहिकं वा तृतीयकचतुर्थकं वातपित्तकफोद्भूतं सन्निपातोग्रतेजसम् अन्यदुःखदुराधर्षं कर्म चाभिचारिकं धातुस्थं कफसम्मिश्रं विषमकामसम्भवं भूताभिषङ्गसगर्तं भूतचेष्टादिसंस्थितं शिवाज्ञां घोरमन्त्रेण पूर्ववृत्तं स्वयं स्मर जहि देहं मनुष्यस्य दीपं गच्छ महाज्वर कृत्वा तु कवचं दिव्यं सर्वव्याधिभयार्दनं न बाधन्ते व्याधयस्तं बालग्रहभयाश्च ये लोताविस्फोटकं घोरा शिरोर्तिच्छर्दिविग्रहं कामलाक्षयकासञ्च गुल्माश्मरिभगन्धरान् शूलोन्मादञ्च हृद्रोगं यक्रतं पाण्डुविद्रधिम् अतिसारादयो रोगा डाकिनीग्रहपीडितां पामाविचर्चिकाद्रो कुष्ठव्याधिविशार्दनं स्मरणान्नाशयत्याशो कवचं शूलपाणिनः यस्तु स्मरति नित्यं वै यस्तु धारयते नरः समुक्तः सर्वपापेभ्यो वसेच्छिवपुरे चिरम् सख्यव्रतस्य दानस्य यज्ञस्यास्तेव शास्त्रतः न संख्या विद्यते शम्भोः सर्वकामफलप्रदम् श्रोतव्यं सततं भक्त्या कवचं सर्वकामिकं लिखितं तिष्ठते यस्य गृहे सम्यगनुत्तमं न तत्र कलहोद्वेगं नाकालमरणं भवेत् नाल्पप्रजाः स्त्रियस्तत्र न दौर्भाग्यसमाश्रिताः तस्मान्माहेश्वरं नाम कवचं सुरगणार्चितं श्रोतव्यं पठितव्यं च मन्तव्यं भावुकप्रदं माहेश्वरस्य कवचं सर्वव्याधिनिशोधनं यः पठेच्चेन्नरो नित्यं सव्रजेच्छाङ्करं पुरम् श्रीमाहेश्वरकवचं श्रीमहेश्वरार्पणमस्तु। ॐ श्रीमहेश्वराय नमः।